अथ तृतीयोऽध्यायः। नारद उवाच हिरण्यकशिपुराजन्नजेयमजरामरम् आत्मानमप्रतिद्वन्द्वमेकराजं व्यधित्सत सतेपे मन्दरद्रोण्यां तपः परमदारुणम् ऊर्ध्वबाहुर्नभो दृष्टिः पादाङ्गुष्ठाश्रितावनिः जटादिधितिभिरेजे संवर्तार्क इवांशुभिः तस्मिंस्तपस्तप्यमाने देवास्थानानि भेजिरे तस्य मूर्ध्नः समुद्भूतः सधूमोऽग्निस्तपोमयः तिर्यगूर्ध्वमधो लोकानतपद्विश्वगीरितः चुक्षुभुर्नद्युदन्वन्तः सद्वीपाद्रिश्च चालभूः निपेतुः सग्रहास्तारा जज्वलुश्च दिशो दश तेन तप्ता दिवं त्यक्त्वा ब्रह्मलोकं ययुःसुराः धात्रे विज्ञापयामासुर्देवदेव जगत्पते दैत्येन्द्रतपसा तप्ता दिवि स्थातुं न शक्नुमः तस्य चोपशमं भूमन् विधेहि यदि मन्यसे लोकान् यावन्नक्ष्यन्ति बलिहारास्तवाभिभूः तस्यायं किल संकल्पश्चरतो दुश्चरं तपः श्रूयतां किं न विदितस्तवाथापि निवेदितः सृष्ट्वा चराचरमिदं तपो योगसमाधिना अध्यास्ते सर्वधिष्ण्येभ्यः परमेष्ठी निजासनं तदहं वर्धमानेन तपो योगसमाधिना कालात्मनोश्च नित्यत्वात् साधयिष्ये तथात्मनः अन्यथेदं विधास्येऽहमयथा पूर्वमोजसा किमन्यैः कालनिर्धूतैः कल्पान्ते वैष्णवादिभिः इति शुश्रूम निर्बन्धं तपः परममास्थितः विधत्स्वानन्तरं युक्तं स्वयं त्रिभुवनेश्वर तवासनं द्विजगवां पारमेष्ठ्यं जगत्पते भवाय श्रेयसे भूत्यै क्षेमाय विजयाय च इति विज्ञापितो देवैर्भगवानात्मभूर्नृप परीतो भृगुदक्षाद्यैर्ययौ दैत्येश्वराश्रमं न ददर्श प्रतिच्छन्नं वल्मीकतृणकीचकैः पिपीलिकाभिराचीर्णमेधस्त्वङ्मांसशोणितं तपन्तं तपसा लोकान् यथा भ्रापिहितं रविं विलक्ष्य विस्मितप्राह प्रहसन् हंसवाहनः ब्रह्मोवाच उत्तिष्ठोत्तिष्ठ भद्रं ते तपःसिद्धोऽसि काश्यप वरदोऽहमनुप्राप्तो व्रियतामीप्सितो वरः अद्राक्षमहमेतत्ते हृत्सारं महदद्भुतं दंशभक्षितदेहस्य प्राणा ह्यस्थिषुषेरते नैतत्पूर्वर्षयश्चक्रुर्न करिष्यन्ति चापरे निरम्बुर्धारयेत् प्राणान् को वै दिव्यसमाः शतं व्यवसायेन तेनेन दुष्करेण मनस्विनां तपोनिष्ठेन भवता जितोऽहं दितिनन्दन ततस्त आशिषः सर्वा ददाम्यसुरपुङ्गव मर्त्यस्य ते अमर्त्यस्य दर्शनं नाफलं मम। नारद उवाच इत्युक्त्वादिभवो देवो भक्षिताङ्गं पिपीलिकैः कमण्डलुजलेन उक्षद्दिव्येनामोघराधसा स तत्कीचकवल्मीकात् सह ओजो बलान्वितः सर्वावयवसम्पन्नो वज्रसंहननो युवा उत्थितस्तप्तहेमाभो विभावसुरिवैधसः स निरीक्ष्याम्बरे देवं हंसवाहमवस्थितं ननाम शिरसा भूमौ तद्दर्शनमहोत्सवः उत्थाय प्राञ्जलिः प्रह्व ईक्षमाणो दृशा विभुं हर्षाश्रुपुलकोद्भेदो गिरा गद्गदया गृणात् हिरण्यकशिपुरुवाच कल्पान्ते कालसृष्टेन योन्धेन तमसावृतम् अभिव्यनग्जगदिदं स्वयं ज्योतिस्वरोचिषा आत्मना त्रिवृता चेदं सृजत्यवतिलुम्पति रजःसत्त्वतमोधाम्ने पराय महते नमः नम आद्याय बीजाय ज्ञानविज्ञानमूर्तये प्राणेन्द्रियमनोबुद्धिविकारैर्व्यक्तिमीयुषे त्वमीशिषे जगतस्तस्थुषश्च प्राणेन मुख्येन पतिः प्रजानां चित्तस्य चित्तेर्मन इन्द्रियाणां पतिर्महान् भूतगुणाशयेषः त्वं सप्ततन्तून् वितनोषि तन्वात्रय्या चातुर्होत्रकविद्यया च त्वमेक आत्मात्मवतामनादिरनन्तपारः कविरन्तरात्मा त्वमेव कालो निमिषो जनानामायुर्लवाद्यावयवैः क्षिणोषि कूटस्थ आत्मा परमेष्ठ्यजो महास्त्वं जीवलोकस्य च जीव आत्मा त्वत्तः परं नापरमप्यनेजदेजच्च किञ्चिद्व्यतिरिक्तमस्ति विद्याः कलास्ते तनवश्च सर्वा हिरण्यगर्भोऽसि बृहत्त्रिपृष्ठः व्यक्तं विभो स्थूलमिदं शरीरं येनेन्द्रियप्राणमनोगुणास्त्वं भुङ्क्षे स्थितो धामनि पारमेष्ठ्ये अव्यक्त आत्मा पुरुषः पुराणः अनन्ताव्यक्तरूपेण येनेदमखिलं ततं चिदचिच्छक्तियुक्ताय तस्मै भगवते नमः यदि दास्यस्यभिमतान् वरान् मे वरदोत्तम
भूतेभ्यस्त्वद्विसृष्टेभ्यो मृत्युर्मा भून्मम प्रभो नान्तर्बहिर्दिवानक्तमन्यस्मादपि चायुधैः न भूमौ नाम्बरे मृत्युर्न नरैर्न मृगैरपि व्यसुभिर्वा सुमद्भिर्वा सुरासुरमहोरगैः अप्रतिद्वन्द्वतां युद्धे ऐकपत्यं च देहिनां सर्वेषां लोकपालानां महिमानं यथात्मनः तपोयोगप्रभावाणां यन्नरिष्यति कर्हिचित् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे हिरण्यकशिपोर्वरयाचनं नाम तृतीयोऽध्यायः।